ओम दिवाकराय विद्महे प्रभाकराय धीमहि तन्नो सूर्य प्रचोदयात् महाग्राय नमः। ओम अधिदेवताय स्वाहा प्रत्याधिदेवताय नमः। इष्टो देवीभ्यः स्वाहा मातृदेव्यै नमः। निशाकराय विद्महे कृपाकराय धीमहि तन्नो चंद्र प्रचोदयात् चंद्र महाग्राय नमः। अधिदेवताय स्वाहा प्रत्याधिदेवताय इष्टो देवीभ्यो स्वाहा भुवनेश्वरी देव्यै नमः। अंगारकाय विद्महे भूमिपुत्राय धीमहि तन्नो भौम प्रचोदयात् भौम महाग्राय नमः। ओम अधिदेवताय स्वाहा प्रत्याधिदेवताय नमः। ओम इष्टो देवीभ्यः स्वाहा बगलामुखी देव्यै नमः। रोहिण्याय विद्महे बिन्दुसुताय धीमहि तन्नो बुध प्रचोदयात् बुध महाग्राय नमः। अधिदेवताय स्वाहा प्रत्याधिदेवताय इष्टो देवीभ्यः स्वाहा त्रिपुरा सुंदरी देव्यै नमः। ओम आंगिरसाय विद्महे सुराचार्याय धीमहि तन्नो देव प्रचोदयात् स्वाहा बृहस्पति महाग्राय नमः। अधिदेवताय स्वाहा प्रत्याधिदेवताय इष्टो देवीभ्यो स्वाहा उग्रतारा देव्यै नमः। ओम स्वाय विद्महे भृगुपुत्राय धीमहि तन्नो शुक्र प्रचोदयात् स्वाहा शुक्र महाग्राय नमः। अधिदेवताय स्वाहा प्रत्याधिदेवताय इष्टो देवीभ्यो स्वाहा कमलात्मिका देव्यै नमः। ओम शनीश्वराय विद्महे सूर्यपुत्राय धीमहि तन्नो सौर्य प्रचोदयात् स्वाहा शनीश्वर महाग्राय नमः। अधिदेवताय स्वाहा प्रत्याधिदेवताय नमः। इष्टो देवीभ्यो स्वाहा दक्षिणकालिका देव्यै नमः। बिन्दुसुताय सिंहाय धीमहि तन्नो राहु प्रचोदयात् राहु महाग्राय नमः। अधिदेवताय स्वाहा प्रत्याधिदेवताय ओम इष्टो देवीभ्यो स्वाहा छिन्नमस्ता देव्यै नमः। ओम धूम्रासनाय विद्महे धूम्रवर्णाय धीमहि तन्नो केतु प्रचोदयात् स्वाहा केतु महाग्राय नमः। अधिदेवताय स्वाहा प्रत्याधिदेवताय देवताय धूम धूमावती देव्यै नमः। पंचलोकपाल विनायकादि पंचलोकपालेभ्यो नमः। ग्रहरूपी जनार्दनाय स्वाहा लग्ने भैरवी देव्यै स्वाहा नमः। ओम अनंतादि अष्टपुराणागेभ्यो नमः। ओम पद्मवादि नागपत्नीभ्यो नमः। वाचस्पति ब्रह्मणे नमः। सनकादि सप्तमनुष्यभ्यो नमः। ओम तिथिभ्यो नमः। ओम योगेभ्यो नमः। ओम करणेभ्यो नमः।